ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीर्मेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु या यन्तरायाश्च बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णा सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम् अभूतिं असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्या मयि श्रीहृतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम् यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीर्मेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु या यन्तरायाश्च बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णा सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम् अभूतिं असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्या मयि श्रीहृतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः करणिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम्। यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीर्मेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु। या यन्तरायाश्च बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरुणध मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्यस्या मयि श्रीः यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु सिग्धानि चिक्ले त्वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः करणिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम्। यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीर्मेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु। या यन्तरायाश्च बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम्। अभूतिम् असवृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ईश्वरीं सर्वभूतानां तामिहोपहरे श्रियं। मनसः काममाकोतिं वाचः सत्यमसीमहि। पशूनां रूपमन्यस्या मयि श्रीः श्रतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमं। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। तां मावह जातवेदो लक्ष्मीमनपगामनीं। यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम्। यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं। सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां। चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। तां मावह जातवेदो लक्ष्मीमनपगामनीं। यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं। श्रियं देवीमुपहर्ये शिरमा देवी जुषतां। कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं। तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं। चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं। तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीरमेन स्वत्वां त्वां मृडे। आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः। तस्य फलानि तपसानुदन्तु। या यन्तरायाश्च बह्या लक्ष्मीः। उपैतु मां देवसखः कीर्तिश्चायमर्णासः। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम्। अभूतिम् असवृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ईश्वरीं सर्वभूतानां तामिहोपहरे श्रियं। मनसः काममाकोतिं वाचः सत्यमसीमहि। पशूनां रूपमन्यस्या मयि श्रीः श्रतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमं। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। तां मावह जातवेदो लक्ष्मीमनपगामनीं। यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम्। यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं। सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां। चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। तां मावह जातवेदो लक्ष्मीमनपगामनीं। यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं। श्रियं देवीमुपहर्ये शिरमा देवी जुषतां। कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं। तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं। चन्द्रां प्रभासा यशसा ज्वलन्तीं। श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीर्मेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु। या यन्तरायास्य बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं। मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्या मयि श्रीहृतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम्। यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां। कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं। चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीर्मेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु। या यन्तरायास्य बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं। मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्या मयि श्रीहृतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम्। यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां। चन्द्रां हिरण्यमयं लक्ष्मीं जातवेदो आवह तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीरमेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु। या यन्तरायाश्च बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णा सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम् अभूतिं असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्यस्या मयि श्रीहृतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम्। यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीरमेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु। या यन्तरायाश्च बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णा सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम् अभूतिं असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्यस्या मयि श्रीहृतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम्। यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीर्मेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु। या यन्तरायाश्च बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। च्युत्पिपासां मलां ज्येष्ठां लक्ष्मीं नासाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्यस्या मयि श्रीः यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम्। यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीर्मेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु। या यन्तरायाश्च बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। च्युत्पिपासां मलां ज्येष्ठां लक्ष्मीं नासाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करेश्वरीम्। ऐश्वर्यं सर्वभूतानां तामिहोपहरे श्रियं मनसः काममाकोतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्या मयि श्रीः श्रतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहं यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीरमेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु या यन्तरायाश्च बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम् अभूतिम् असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं मनसः काममाकोतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्या मयि श्रीः श्रतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहं यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीर्मे न स्वतां त्वां मृडे। आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्या फलानि तपसानुदन्तु। यायन्तरायास्य बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णासः। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम्। अभूतिम् असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं। मनसः काममाकोतिं वाचः सत्यमसीमहि। पशूनां रूपमन्यस्या मयि श्रीः यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमं। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम्। यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां। कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं। चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीर्मे न स्वतां त्वां मृडे। आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्या फलानि तपसानुदन्तु। यायन्तरायास्य बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णासः। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम्। अभूतिम् असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं। मनसः काममाकोतिं वाचः सत्यमसीमहि। पशूनां रूपमन्यस्या मयि श्रीः यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमं। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम्। यः शुचिव्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयं लक्ष्मीं जातवेदो आवह तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीरमेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु या यन्तरायाश्च बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम् अभूतिं असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्या मयि श्रीः यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु चिग्धानि चिक्ले त्वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम् यः शुचिव्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरणिं सुवर्णरजस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह तां मावह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्य पूर्वां रथमद्यां हस्तिनादप्रमोदनीं श्रियं देवीमुपहर्ये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्रकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहरे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मनिं शरणं प्रपद्ये। आलक्ष्मीरमेन स्वत्वां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पृत्वा वृक्षोद्बिल्वः तस्य फलानि तपसानुदन्तु या यन्तरायाश्च बह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्चायमर्णासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्यं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नासाम्यहम् अभूतिं असमृद्धिं च सर्वां निरुणद मे गृहात्। गन्धद्वारां दुराधरसां नित्यपुष्टां करेश्वरीम् ऐश्वरीं सर्वभूतानां तामिहोपहरे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्या मयि श्रीः यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु सिग्धानि चिकले त्वसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करणिं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः कर्णिं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दस्वस्वान् विन्देयं पुरुषानहम्। यः शुचीप्रतो भूत्वा जुह्यादाजवन्महं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्।